चक्रेण संयदि हतः अभि बलिः महात्मा शुक्रेण जीवित तनुः क्रतुवर्धितोष्मा क्रतुवर्धित उष्मा विक्रान्तिमान् भय निलीन सुरां त्रिलोकीं चक्रे वशे सह तव चक्रमुखाद् अभीतः शक्रेण संयदिहतो बिबलिर्महात्मा शुक्रेण जीविततनु क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीन सुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखाद् अभीतः पुत्रार्ति दर्शनवशाद् अतिथिः विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वद् पूजनं तदुदितं हि पयोव्रताख्यं पयोव्रत आख्यं सा द्वादश अहम् अधरद् त्वयि भक्तिपूर्णा पुत्रार्तिदर्शनवशाद् अदितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशाहमधरत् त्वयि भक्तिपूर्णा तस्य अवदौ त्वयि निलीनमदेः अमुष्याः श्यामः चतुर्भुजवपुः स्वयम् आविरासीः नम्रां च ताम् इह भवत्तनयः भवेयम् गोप्यं मदीक्षणम् इति प्रलभन् अयासि तस्यावदौ त्वयि निलीनमदेरमुष्या श्यामचतुर्भुजवपो स्वयमाविरासि नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलभन्नयासि त्वं काश्यपे तपसि सन्निदधत् तदानीं प्राप्तः असि गर्भम् अदितेः प्रणुदः विधात्रा प्रासूदज प्रकटवैष्णव दिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् त्वं काश्यपे तपसि सन्निदधत् तदानीं प्राप्तोऽसि गर्भमदिते प्रणुदो विधात्रा प्रासूदज प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तम् अभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जय इति जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे पडुतमं वडुरूपम् आदाह
पुण्याश्रमं तमभिवर्षति पुष्पवर्षै हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेदि नुदः पितृभ्यां त्वं तत्क्षणे पडुतमं वडुरूपमाधा तावद् प्रजापति मुगैः उपनीय मौञ्जी दण्ड अजिनाक्ष वलयादिभिः अर्च्यमानः देदीप्यमान बभुः ईश कृत अग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृत अश्वमेधम् तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादिभिरर्च्यमाना देदीप्यमान वपुरीश कृताग्निकार्य त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिम उचित गौरवं प्राक् व्यावृण्वत इव धरणीं चलयन् अयासि छत्रं परोष्मदि ऋणार्तम् इव आदधानः दण्डं च दानवजनेषु इव सन्निधातुम् गात्रेण भावि महिमोजितगौरवं प्राक् व्यावृण्वदेव धरणीं चलयन्नयासि छत्रं परोष्मदिरणार्तमिवाददानो दण्डं च दानवजने शिव सन्निधातुम् तां नर्मद उत्तरतटे नर्मदोत्तरतटे हयमेधशालाम् आसेदुषि त्वयि रुजा तव रुद्धनेत्रैः भास्वान् किम् एषः किमेष दहनोनु सनत्कुमारः योगीनु कः अयम् इति शुक्रमुखैः शशङ्के तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषि त्वयि रुजा तव रुद्रनेत्रैः भास्वान् किमेष दहनोनु सनत्कुमारो योगीनु कोऽयमिति शुक्रमुखैः शशङ्के आनीतम् आशु भृगुभिः महसा अभिभूतैः महसाभिभूतैः त्वां रम्यरूपम् असुरः रम्यरूपमसुर पुलगावृताङ्क पुलग आवृत अङ्कः भक्त्या समेत्य सुहृदि परिणिज्य पादौ तद् तोयम् अन्वदृत तत्तोयमन्वदृत तद् तोयम् अन्वदृत मूर्धनि तीर्थतीर्थम् आनीतमाशु भृगुभिः महसाभिभूतैः त्वां रम्यरूपमसुर पुलगावृताङ्क भक्त्या समेत्य सुहृदि परिणिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिः द्विजेषु विश्वासतः नु तदिदं दितिजः
अभिलेपे यद् ते यत्ते पदाम्बु गिरिशस्य शिरोबिलाल्यं सह त्वं विभो गुरुपुरालय पालयेदा प्रह्लादवंशजदया क्रतुभिर्द्विजेषु विश्वासदो नु तदिदं दिदिजो बिलेबे यत्ते पदाम्बुगिरिशस्य शिरोबिलाल्यं सत्वं विभो गुरुपुरालय पालयेदा।